अहं हरे तव दासो भविदास्मि भूया मनस्मरेदा सुपधिर्गुणांस्ते गृणेद वा कर्म करोदु काया न ना नागपृष्टं न ना च पारमेष्ट्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा समञ्जसा त्वा विरहय्यकाङ्क्षे अजादपक्षा इवमादरं खगा स्तन्यं यदा वल्सतराक्षुधार्था प्रियं प्रियेव द्विषुतं विषन्ना मनोरविन्दाक्ष द्रुधिक्षधे त्वा मामोत्तमश्लोकजनेषु सङ्ख्यम् संसारचक्रे भूमद स्वकर्मभिन्माययात्मात्मा जदारगेः श्वासक्तचित्तस्य न